गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। श्रीमहागणाधिपतये नमः। श्रीशिवसहस्रनामस्तोत्ररत्नपीठिका। वन्दे शम्भुमुमापतिं सुरगुरुं वन्दे जगत्कारणम् वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिम् वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियम् वन्दे भक्तजनाश्रयं च वरदम् वन्दे शिवं शङ्करम्। वासुदेवः ततः स प्रयतो भूत्वा मम तात युधिष्ठिरा प्राञ्जलिः प्राह विप्रर्षिर्नाम सङ्ग्रहमादितः। उपमन्युः ब्रह्म प्रोक्तैर्ऋषिप्रोक्तैर्वेद वेदाङ्गसम्भवैः सर्वलोकेषु विख्यातं स्तुत्यं स्तोष्यामि नामभिः। महद्भिर्विहितैः सत्यैः सिद्धैः सर्वार्थसाधकैः ऋषिणा तण्डिना भक्त्या कृतैर्वेदकृतात्मना यथोक्तैः साधुभिः ख्यातैर्मुनिभिस्तत्त्वदर्शिभिः प्रवरं प्रथमं स्वर्ग्यं सर्वभूतहितं शुभम् श्रुतैः सर्वत्र जगति ब्रह्मलोकावतारितैः सत्यैस्तत्परमं ब्रह्म ब्रह्म प्रोक्तैः सनातनम्। वक्ष्ये यदुकुलश्रेष्ठ शृणुष्वावहितो मम वरयैनं भवं देवं भक्तस्त्वं परमेश्वरम्। तेन ते श्रावयिष्यामि यत्तद्ब्रह्म सनातनम्। न शक्यं विस्तरात् कृत्स्नं वक्तुं शर्वस्य केनचित् युक्तेनापि विभूतीनामपि वर्षशतैरपि यस्यादिमध्यमान्तानि गम्यन्ते न सुरैरपि कस्तस्य शक्नुयाद्वक्तुं गुणान् कास्येन माधव। किन्तु देवस्य महतः संक्षिप्तार्थपदाक्षरम् शक्तितश्चरितं वक्ष्ये प्रसादात्तस्य धीमतः। अप्राप्य तु ततोऽनुज्ञां न शक्यस्तोतुमीश्वरः यदा तेनाभ्यनुज्ञातस्तुतो वै स तदा मया। अनादिनिधनस्याहं जगद्योनेर्महात्मनः नाम्नां किञ्चित् समुद्देशं वक्ष्याम्यव्यक्तयोगिनः। वरदस्य वरेण्यस्य विश्वरूपस्य धीमतः शृणु नाम्नां च यं कृष्ण यदुक्तं पद्मयोनिना। दशनामसहस्राणि यान्याह प्रपितामहः तानि निर्मथ्य मनसा दध्नो घृतमिवोद्धृतम्। गिरेः सारं यथा हेम पुष्पसारं यथा मधु घृतात्सारं यथा मण्डं तथैतत्सारमुद्धृतम्। सर्वपापापहमिदं चतुर्वेदसमन्वितम् प्रयत्नेनाधिगन्तव्यं धार्यं च प्रयतात्मना। माङ्गल्यं पौष्टिकं चैव रक्षोघ्नं पावनं महत् इदं भक्ताय दातव्यं श्रद्धया नास्तिकाय च। नाश्रद्धधानरूपाय नास्तिकायाजितात्मने यश्चाभ्यसूयते देवं कारणात्मानमीश्वरम्। स कृष्ण नरकं याति सह पूर्वैः सहात्मजैः। इदं ध्यानमिदं योगमिदं ध्येयमनुत्तमम् इदं जप्यमिदं ज्ञानं रहस्यमिदमुत्तमम्। यं ज्ञात्वा ह्यन्तकालेऽपि गच्छेत परमां गतिम्। पवित्रम् मङ्गलम् मेध्यम् कल्याणमिदमुत्तमम्। इदम् ब्रह्मा पुरा कृत्वा सर्वलोकपितामहः। सर्वस्तवानाम् राजत्वे दिव्यानाम् समकल्पयत्। तदा प्रभृति चैवायमीश्वरस्य महात्मनः। स्तवराज इति ख्यातो जगत्यमरपूजितः। ब्रह्मलोकादयम् स्वर्गे स्तवराजोऽवतारितः। यतस्तण्डिः पुरा प्राप तेन तण्डिकृतोऽभवत्। स्वर्गाच्चैवात्र भूलोकम् तण्डिना ह्यवतारितः। सर्वमङ्गलमाङ्गल्यम् सर्वपापप्रणाशनम्। निगदिष्ये महाबाहो स्तवानामुत्तमम् स्तवम्। ब्रह्मणामपि यद्ब्रह्म पराणामपि यत्परम्। तेजसामपि यत्तेजस्तपसामपि यत्तपः। शान्तानामपि यः शान्तो द्युतीनामपि या द्युतिः। दान्तानामपि यो दान्तो धीमतामपि या च धीः। देवानामपि यो देव ऋषीणामपि यः ऋषिः। यज्ञानामपि यो यज्ञः शिवानामपि यः शिवः। रुद्राणामपि यो रुद्रः प्रभा प्रभवतामपि। योगिनामपि यो योगी कारणानाम् च कारणम्। यतो लोकाः सम्भवन्ति सम्भवन्ति यतः पुनः। सर्वभूतात्मभूतस्य हरस्यामिततेजसः। अष्टोत्तरसहस्रम् तु नाम्नाम् सर्वस्य मे शृणु। यच्छ्रुत्वा मनुजव्याघ्र सर्वान् कामानवाप्स्यसि। इति श्रीशिवसहस्रनामस्तोत्ररत्नपीठिका समाप्ता। अथ श्रीशिवसहस्रनामस्तोत्ररत्नम्। ॐ स्थिरस्थाणुः प्रभुर्भीमः प्रवरो वरदो वरः। सर्वात्मा सर्वविख्यातः सर्वः सर्वकरो भवः। जटी चर्मी शिखण्डी च सर्वाङ्गः सर्वभावनः। हरश्च हरिणाक्षश्च सर्वभूतहरः प्रभुः। प्रवृत्तिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः। श्मशानवासी भगवान् खचरो गोचरोर्दनः। अभिवाद्यो महाकर्मा तपस्वी भूतभावनः। उन्मत्तवेषः प्रच्छन्नः सर्वलोकप्रजापतिः। महारूपो महाकायो वृषरूपो महायशाः। महात्मा सर्वभूतात्मा विश्वरूपो महाहनुः। लोकपालोऽन्तर्हितात्मा प्रसादो नीललोहितः। पवित्रम् च महांश्चैव नियमो नियमाश्रितः। सर्वकर्मा स्वयंभूतादिरादिकरो निधिः। सहस्राक्षो विशालाक्षः सोमो नक्षत्रसाधकः। चन्द्रः सूर्यस्य निःकेतुर्ग्रहो ग्रहपतिर्वरः। आदिरन्तो लयः कर्ता मृगबाणार्पणो नघः। महातपा घोरतपा अदीनो दीनसाधकः। संवत्सरकरो मन्त्रः प्रमाणम् परमम् तपः। योगी योज्यो महाबीजो महारेता महाबलः। सुवर्णरेता सर्वज्ञः सुबीजो बीजवाहनः।